लक्ष्मीशे लोकनिद्रां प्रभजति भुजगाधीशतल्पे सुतृप्ते दृष्ट्वा भीतस्य दातुं शिभिरभिनवैराशितौ नाशयन्तीम् उत्पन्नौ दानवौ तच्छ्रवणमलवजाङ्कौ मधुं कैडभञ्च दुर्गां देवीं प्रपद्ये शरणमघमशेषापदूलनादा विश्वोत्पत्तिप्रणाशस्थितिविहृतिवरे देवि घोरापराजित्रासात्रातुं पुलन्नः उदरपितमघा सङ्कटे स्वीदृशेषु आविर्भूया पुरस्तादिति चरणनता शेषतीर्वाणवर्गां दुर्गां देवीं प्रपद्ये शरणमघमशेषावदन्मूलनादा युद्धे दिव्यदैत्यस्तकलसुरगणान् यस्तदीजेषु दिष्ण्येष्वास्ताप्यस्वान् विधेयान् स्वयमपि तसुता सदा शक्रमुख्यान् क्रमेण तं सामात्यक्तमित्रं मगिषमशमयत्तस्य मूर्धादिरूढां दुर्गां देवीं प्रपद्ये शरणमघमशेषावदन्मूलनादा हन्तुं शुम्भं निशुम्भं विबुधवरनुतां घेवडोलां दिवाद्रावारूढां यूढगर्वां युधि निघतवतीं धूम्रदृच्चण्डमुख्यान् चामुण्डाख्यां प्रधानाम् उपशमितमघारक्तबीजोपसर्गां दुर्गां देवीं प्रपद्ये शरणमघमशेषापदन्मूलनादा ब्रह्मेशस्कन्दनारायणगिरिनरसिंहेन्द्रशक्तीन् स्वभृत्यान् कृत्वा गत्वा निशुम्भं गीतविबुधकुलत्राशिता शेषलोकम् एकीभूयातशुम्भं रणशिरशिरहत्यास्थितामात्मखड्गां दुर्गां देवीं प्रपद्ये शरणमघमशेषापदन्मूलनादा त्रायस्व स्वामिनीति त्रिभुवनजननि प्रार्थना त्वय्यवार्था पाल्यन्ते प्रार्थितायां भगवति शिरोभक्तिन्दुलोके जनन्यां तत्तुभ्यं स्यान्नमस्येत्यविनत विबुधाह्लादवीक्षा विसर्गां दुर्गां देवीं प्रपद्ये शरणमघमशेषापदन्मूलनादा त्रैगुण्यानां गुणानामनुसरणकलाकेलिनानावतारैः त्रैलोक्यत्राणशीलां धनुजकुलवनीं वह्निलीलां सलीलां देवीं सच्चिन्नदीं तां विपुलमुदिनवत्सर्ववीरुवाणवर्गां दुर्गां देवीं प्रपद्ये शरणमघमशेषापदन्मूलनादा एतं सन्तः पठन्तु स्तवमखिलविपज्जालतूलादलाभं क्षुद्रोगध्वान्तभानुप्रथममखिलसङ्कल्पकल्पद्रुकल्पं दौर्घं दौर्घत्यघोरातपतुहिनगरप्रख्यमङ्गो गजेन्द्रः श्रेणीपञ्चास्य देश्यं विपुलभयकालाहितार्क्षप्रभावम् यत्रैव यत्रैव मनोमदीयं तत्रैव तत्रैव तव स्वरूपम् यत्रैव यत्रैव शिरोमदीयं तत्रैव तत्रैव पदद्वयं ते त्रिकालदेवतात्मिका श्री दुर्गा परमेश्वर्यै नमः प्रार्थनां समर्पयामि।